श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं ईशादिदेवतायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दम् 6 अध्यायं 1 त्रिसिरन् वदम्। ओं नमः चण्डिकायै ऋषयो वोचुः सूत महाभागमिट्टं ते वचनामृतं न तृप्ता स्मो वयं भीत्वा द्वैपायनकृतं शुभं पुनस्त्वां पृष्टुमिच्छामः गतां पौराणिकीं शुभां वेदेऽपि कथितां रम्यां प्रसिद्धां पापनाशिनीं वृद्रासुर इति ख्यातो वीर्यवां त्वष्टुरात्मजः स कथं निहतसङ्ख्ये वासवेन महात्मना त्वष्टा वै सुरपक्षीयः तत्पुत्रो बलवत्तरः शक्रेण कथितः कस्मात् ब्रह्मयोनिर्महाबलः। देवा सत्त्वगुणोत्पन्ना मानुषा राजसा स्मृताः तिर्यञ्च तामसा प्रोक्ताः पुराणगमवादिभिः विरोधोऽत्र महान् पादी नूनं शतमकेनः छलेन बलवान् वृत्रः शक्रेण विनिपातितः विष्णुप्रेरयिता तत्र स तु सत्त्वतरः परः प्रविष्टभविमध्ये स छत्पना भगवान् प्रभुः सन्धिं विधाय स ह्येवं मन्त्रितोऽसौ महाबलः हरिभ्यां सत्यमुत्सृज्य जलपेनेन शातितः कृतमिन्द्रेण हरिणा किमेतत्सुतसाहसं महोऽन्तोऽपि च मोहेन वञ्चिता पापबुद्धयः अन्यायवर्तिनो इत्यर्थं भवन्ति सुरसत्तमाः सदाचारेण युक्तेन देवाशिष्टत्वमागताः। एवं विशिष्टधर्मेण शिष्टत्वं कीदृशं पुनः हत्वा वृत्रं तु विश्वस्तं शक्रेण छद्मना पुनः प्राप्तं पापफलं नो वा ब्रह्म महत्यां समुद्भवं किं च त्वया प्रोक्तं वृत्रासुरवधकृतः श्रीदेव्या इति तच्चापि चित्तं मोहयतीह नः। सूत उवाच शृण्वन्तु मुनयो वृत्तं वृत्रासुरवधाश्रयं यदेन्द्रेण च सम्प्राप्तं दुःखं सत्यासमुद्भवम् एवमेव पुरा पृष्टो व्यासः सत्यवती स्वतः परीक्षितेन राज्ञापि स यदाह च तद्ब्रुवे जनमेजयो वच कथमेकवदोद्वाभ्यां कृतस्यान् मुनिपुङ्गव तदेतत् श्रोतुमिच्छामि परं कौतूहलं हि मे महतां चरितां शृण्वन् को व्रजेत मानवः कथयां वैभवं त्वं वृत्रासुरवधाश्रितं व्यासोवाच धन्योऽसि राज्यं स्तव बुद्धिदृशी जाता पुराणश्रवणोति सादरापि त्वामृतं देववरास्तु सर्वथा भाने विदृक्ष्णा प्रभवन्ति वै पुनः दिने दिने ते अधिक भक्तिभावः कथासु राजन्महनीय कीर्ते श्रोता यदैक प्रवण शृणोति वक्ता तदा प्रीतमना प्रवीति युद्धं पुरा वासववृत्तयोर्यद् वेदे प्रसिद्धं चित्रं किमत्र नृपते हरिवज्भृद्भयां यच्छड्भना विनिहतस्त्री शिरोत वृत्रः मायाफलेन मुनयोऽपि विमोहितास्ते चक्रुच्च विन्ध्यमनिशं किलं पापभीताः विष्णु सदैव कपटेन जगान दैत्यान् सत्त्वात्ममूर्तिरपि मोहमवाप्य कामं कोऽन्योऽस्ति तां भगवतीं मनसा विजेतुं शक्तः समस्तजनमोहकरीं भवानीं मध्यास्ति योनिषु सहस्रयुगेषु सत्यः साक्षात् भवत्यपि यया विनियोजितोऽत्र नारायणो नरसको भगवान् अनन्तः कार्यं करोति विहितं कदाचित् देहं धनं गृहमिदं स्वजनामदीयं पुत्रा कलत्रमिति मोहमुपेत्य सर्वः पुण्यं करोत्यथ च पापशयं करोति माया गुणैरतिबलैर्विकलीकृतो यत् न जातु मोहं क्षपितुं नरक्षमः कच्चिद् भवेद् भूपपरावरार्तवित् विमोहितस्तैत्री प्रभिरेव मूलतो वशीकृतात्मा जगति तले भृशं हततौ मायया विष्णु वासवो मोहितं भृशं जग्नतुश्चट्मना
वृत्रं स्वार्थसाधनतत्परो तदहं सम्प्रवक्ष्यामि वृत्तान्तमवनीपते कारणं पूर्ववैरस्य वृत्रवासवयोर्मितः त्वष्टा प्रजापतिह्यासीत् देवसृष्टो महातपः देवर्णां कार्यकर्ता च निपुणो ब्राह्मणप्रियः सपुत्रं वैत्रिशिरः समिन्द्र द्वेषात् किलासृजत् विश्वरूपेति विख्यातं नाम्ना रूपेण मोहनं त्रिभिः सवदनैः श्रेष्ठैः व्यरोचत मनोहरैः त्रिभिर्भिन्नानि कार्याणि मुखैः समकरोन्मुनिः वेदानेकेन सोऽतीते सुरां चैकेन सोऽभिपद् तृतीयेन दिशः सर्वयुगपच्च निरीक्षते त्रिशिरो भोगमुत्सृज्य तपश्चक्रे सुदुष्करं तपस्वी च मृदुर्दान्तो धर्ममेव समाश्रितः पञ्चाग्निसाधनं काले पादपाग्रे निवेशनं जलम् निराहारोजितात्मासो त्यक्तः सर्वपरिग्रहः तपश्चचार मेधावी दुष्करं मन्दबुद्धिभिः तं च दृष्ट्वा तपस्यन्तं केदमाप शचीपतिः विषादम् अगमत् तत्र शक्रोऽयम् आत्मभूदिति दृष्ट्वा तस्य तपोवीर्यं सत्यं चामित तेजसः चिन्तां च महतीं प्राप ह्यनीशं पाकनशासनः विवर्धमान त्रिशिरा मामयं शातयिष्यति नोपेक्ष सर्वदा शत्रुः वर्धमान फलो बुधैः तस्मादुपाय कर्तव्यः तपो नाशाय साम्प्रतं कामस्तु तपसां शत्रुः कामान् नश्यति वै तपः तदैवाद्य प्रकर्तव्यं भोगस आज्ञापयत्सोऽप्सरसः त्वाष्ट्रपुत्र प्रलोभने उर्वशीं मेनकां रम्भां कृताचीं च तिलोत्तमां समाहूय प्रवीचक्रः तास्तदा रूपगर्विताः प्रियं कुरु त्वं मे सर्वाः कार्येद्य समुपस्थिते यत्तो मेद्यमहं शत्रुः तपस्पति दुर्जयः कार्यं कुरुते गच्छ त्वं प्रलोभयतमाचिरं शृङ्गारवेशैः विविधैः हावै देहसमुद्भवैः प्रलोभयत पत्रं वः शमयध्वं ज्वरं मम अस्वस्थोऽहं महाभागाः तस्य ज्ञात्वा तपोफलं फलवानासनं मेद्य गृहीष्यत्य विलम्पितः पयं मे समुपाया तच्छ्रुत्वा वचनं नार्य ऊचुस्तं प्रणता पुरः मभयं कुरु देवेश यतिष्याम प्रलोभने यथा न स्यादभयं तस्मात् तथा कार्यं महाद्युते नृत्यगीतविहारैश्च मुने तस्य प्रलोभने कटाक्षैरङ्गभेदैश्च मोहयित्वा मुनिं विभो लोलुपं वशमस्माकं करिष्यामो नियन्त्रितं व्यासोवाच इत्याभाष्य हरिं नार्यो युयुस्त्री शिरसोऽन्तिकं कुर्वन्त्यो विविधान् भावान् कामातिर्त्रोचितानपि घायन्त्यस्तालभेदैस्तान् नृत्यन्त्य पुरतो मुनेः तं प्रलोभयितुं चक्रुः नानाभावान् वराङ्गनाः नापश्यत्स तपोराशिरङ्ग दिनानि कतिचित्तस्युः नार्यस्तस्याश्रमे वरे कुर्वन्त्यो गानहृद्यादि प्रभञ्जानतिमोहदान् न च चालयदा कामं ध्यानाच्च त्रिशिरा मुनिः परावृत्य तथा देव्यः पुनः शक्रमुपतिताः कृताञ्जलिपुटा सर्वा देवराजमदाब्रुवन् श्रान्तादीना भयत्रस्ता विवर्णवदनाभृशं देवदेव महाराज यत्रश्च परमकृतः न शक्यो दुरादर्शो धैर्या चालयितुं विभो उपायोऽन्य प्रकर्तव्यः सर्वदा भागशासन नास्माकं बलमेतस्मिन् तापसे विजितेन्द्रिये तृष्ट्या वयं न शब्दास्म यदनेन महात्मना मुनि विसृजाप्सरसशक्रः चिन्तयामास मन्दति तस्यैव च वदोपायं पापपुत्रसाम्प्रतं विसृज्य लोकसंलज्जां स तथा पापभयं वृषं चकार पापबुद्धिं तु तद्वदाय महीपते इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां षष्ठस्कन्धे तिरिसरसस्तपोभङ्गाय देवराजेन्द्रद्वारा नानोपाय चिन्तावर्णनं नाम प्रथमोऽध्यायः। ओम श्री जगदम्बार्पणमस्तु।